ॐ उत्तप्तहेमरुचिरां रविचन्द्रवह्नि नेत्रां धनुशरयुतां कुशपाशशूलं रम्यैर्भुजैश्च ददतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम्। ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंहितं हन्यमानं बलं चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलावले पादुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे याति मानिनी। देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्येता दुष्टमय्येव विश्यन्त्यो मद्विभूतयः। ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मुः एकैवासीत् तदाम्बिका। देव्युवाच अहं विभूत्या बहुभिः इह रूपैर्यदा स्थिता तत्संवृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव। ऋषिरुवाच ततः प्रववृते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानाम् असुराणां च दारुणम् शरवर्षैः श्रितैः शस्त्रैः तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूत् भूयः सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतशो मुमुचे यान्यथाम्बिका बभञ्जतानि दैत्येन्द्र तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरे बभञ्जलीलयैर्वोग्र हुङ्कारोच्चारणादिभिः ततः शरशतैर्देवीम् आच्छादयत सोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेद चेषुभिः छिन्ने धनुषि दैत्येन्द्रः तथा शक्तिमथा ददे चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिताम्। ततः खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यधावत्तदा देवीं दैत्यानामधिपेश्वरः तस्या पतत एवाशो खड्गं चिच्छेद चण्डिका धनुर्मुक्तैः शतैर्बाणैः चर्मचार्ककरामलम् हताश्वः तदा दैत्यः छिन्नधन्वा विसारथिः जग्राहमुद्गरं घोरम् अम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः
देव्यास्तं चापि सा देवी तलेनोरस्य ताडय तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैः देवीं गगनमास्थितः तत्रापि सा निराधारा युयुधे तेन चण्डिका नियुद्धं के तदा दैत्यः चण्डिका च परस्परं चक्रतुः प्रथमं सिद्ध मुनिविस्मयकारकम् ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेपधरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायां तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसे सगतासुः पपातोर्व्यां देवी शूलाग्रवीक्षत चालयन् सकलान् पृथ्वीं साब्दिद्वीपां सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवाप निर्मलं चाभवन्नभः उत्पातमेघास्सोल्काये प्रागासंस्ते शमं ययुः सरितो मार्गवाहिन्यः तथा संस्तत्र पातिते ततो देवगणा सर्वे हर्षनिर्भरमानसा बभुर्निहते तस्मिन् गन्धर्वा ललितं जगुः अवादयन् तथैवान्ये न नृतुश्चाप्सरो गणाः वपुः पुण्यास्तथा वाताः सुप्रभो भूद्दिवाकरः जज्ज्वलुश्चाग्रयश्शान्ताः शान्ता दिग्जनितस्वनाः ओमिति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुम्भवधो नाम 10मोऽध्यायः।